ओम सुप्रभातम। मंगलाचरणं कुर्मः। ॐ आनिदेव सविता दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 29 पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् 29 पाठे तावत् क्षणमेकं स्क्रीन् दर्शयामि। तत्र गिरौ डश्छन्दसि इति वार्तिकतः आरभ्य अस्माभिः पठनं कृतं। मन्ये एतत् PDF भवन्तः द्रष्टुं शक्नुवन्ति इति चिन्तयामि। गिरि इति उपपदे सति तत्र आत्मानं सर्वे वयं म्यूट् कुर्मः। कोऽपि प्रश्नश्चेत् अन्म्यूट् कुर्मः। अस्तु। गिरौ डश्छन्दसि इत्यत्र गिरि इति उपपदे सति शी धातोः डप् प्रत्ययः भवति। गिरिशः इति लोके प्रयोगः सिद्धः भवति। ततः वेदे गिरिशः इति प्रयोगः सिद्धः भवति। लोके तु तत्र गिरिशयः अधिकरणे शेतेः इत्यनेन तत्र अच् प्रत्ययः एव भवति। अतः गिरिशयः इत्येव प्रयोगः तत्र सिद्धः भवति इति वयं विस्तरेण तत्र दृष्टवन्तः। अधिकरणे शेतेः इत्यनेन अच् प्रत्ययः एव सम्यक्। तदनन्तरं कालिदासकाव्यस्य गिरिशम् उपचचार इत्यत्र लौकिकः प्रयोगः अपि अस्माभिः साधितः। लोमादिपामादिपिच्छादिभ्यः शनेलचः इत्यनेन सूत्रेण गिरिः अस्य अस्ति इति विग्रहे अथवा इत्यर्थे तत्र अस्माभिः शप्रत्ययः साधितः। ततः चरेष्टः इति सूत्रं पठितम्। अधिकरणे उपपदे सति चरधातोः टप् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। किञ्च कुरुषु चरतीति कुरुचरः पुल्लिङ्गे, काचित् यदि महिला तर्हि कुरुचरी इति च स्त्रीलिङ्गे अस्माभिः रूपं साधितम्। ततः भिक्षासेनादायेषु च इति सूत्रं पठितम्। भिक्षा सेना आदाय इति एतेषु उपपदेषु सत्सु कृधातोः टप् प्रत्ययः भवति। भिक्षाचरः सेनाचरः आदायचरः इति रूपाणि साधितानि। आदाय इति ल्यवन्तं भवति इति च अस्माभिः दृष्टम्। प्रेक्ष्य स्थितान् सहचरीम् इति इत्यत्र तु तत्र नाम
सः इति उपपदे सति कथं तर्हि अ, तत्र नाम एषः प्रयोगः सिद्ध्येत टप् प्रत्ययः चरधातोः स्यात् यतः भिक्षासेना आदाय एतेषु उपपदेषु तु सः इति उपपदं नास्ति खलु। अतः तत्र उक्तं पचादिषु चरट् इति पाठः कृतः वर्तते। चरशब्दः टिदन्तः पठितः वर्तते। अतः भिक्षा साः चरट् इत्यनयोः समासे सति पुनः टिदन्तलक्षणे ङीपि भिक्षा सहचरी इति रूपं सिद्धं भवति इति तत्र कश्चन विशेषः अस्माभिः दृष्टः। मान्यः एषः एतावान् विशेषः गते पाठे अस्मत्क्रमे प्रवृत्तः अभूत्। तत्र नवविंशः एषः पाठः आसीत्, अर्थात् एकोनत्रिंशः। अद्य तावत् अस्मत्क्रमे त्रिंशः पाठः आरब्धः भवति पूर्वकृदन्तप्रकरणस्यास्य। मन्ये पठितः विषयः भवद्भिः चिन्तितः स्यात्। चिन्तनं विना शास्त्रं बुद्धौ न तिष्ठति। अतः गतपाठे विचारितं विषयं मनसि संस्थाप्य अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति पुरोग्रतोऽग्रेषु सर्तेः इति। अत्र सूत्रस्य पदच्छेदं पश्यामश्चेत् पुरोग्रतोऽग्रेषु इति सप्तमी विभक्तेः बहुवचनान्तं रूपं भवति। सर्तेः इति तु पञ्चम्यन्तं पदं भवति। तत्र पुरोग्रतोऽग्रेषु इत्यत्र मूलशब्दः भवति पुरोग्रतोऽग्रे इति एकारान्तः मूलशब्दः भवति। समासः अत्र भवति। कथं विग्रहः करणीयः? पुरश्च अग्रतश्च अग्रे च अग्रेति एकारान्ततां भजते। पुरोग्रतोऽग्रयः तेषु पुरोग्रतोऽग्रेषु एवम् इतरेतरयोगद्वन्द्वसमासः अस्मिन् पदे अवगन्तव्यः। तत उच्यते सर्तेः। सर्तेः इति सृधातुः भवति गत्यर्थकः सृगतौ। तस्य स्थिपानिर्देशः कृतः अस्ति। धातूनां निर्देशार्थं पाणिनिः स्थिपधातोः आलम्बनं स्वीकरोति तत्र तत्र सूत्रेषु। किञ्च स्थिपानिर्देशे अपि महत् किञ्चन प्रयोजनं भवति। तत् यङ्लुक् प्रकरणे विस्तरेण ज्ञायते। सद्यः सर्तेः इत्यनेन सृ इति धातुः ऋकारान्तः यः भवति सः अवगन्तव्यः। आम्, एवं तर्हि सूत्रार्थः करणीयः ज्ञातव्यः। तर्हि अत्र कानि कानि पदानि अनुवृत्त्या लभ्यन्ते, के के अधिकाराः अनुवृत्त्या लभ्यन्ते, तत्सर्वं विचारणीयम्। अत्र चरेष्टः इति सूत्रेण इति सूत्रात् टः इति पदम् अनुवर्तते। किञ्च धातोः प्रत्ययः परश्च एते अन्ये अधिकाराः अत्र सम्बद्धाः भवन्ति। तर्हि सूत्रस्य कः अर्थः इति चेत् तदेव किं स्मर्तव्यम्? उपपदव्यवस्था स्मर्तव्या। सा का? सा तत्रोपपदं सप्तमीस्थम्। अस्मिन् सूत्रे सप्तमीस्थं पदं किं? पुरतोऽग्रतोऽग्रेषु। तर्हि एतेन पदेन केषां निर्देशः क्रियमाणः अस्ति? क्षन्तव्यम्। एतेन पदेन केषां निर्देशः क्रियमाणः अस्ति इति चेत् पुरस् इति एकम् अव्ययम् अस्ति। तस्य अग्रतस् इति एकम् अव्ययम् अस्ति। एतदपि सकारान्तं। तस्य अग्रे इति एकारान्तस्य च शब्दस्य
नाम पुरस् अग्रतस् अग्रे एतानि यदा उपपदभूतानि भवन्ति अथवा उपपदरूपेण तिष्ठन्ति तदा सृ इति धातोः तत्र टप् प्रत्ययः भवति। एषः टप् प्रत्ययः कृत् अस्ति इति कारणतः कर्तरि कृत् इति पूर्वं पठितस्य अनुशासनस्य अनुसारेण कर्त्रर्थे कर्तरि कृत् कर्तरर्थे एव एषः अपि टप् प्रत्ययः भवति। एवं रीत्या यस्मिन् प्रकरणे वयम् अष्टाध्याय्यां स्मः तस्मिन् प्रकरणे कस्य अर्थस्य चर्चा अस्ति, कः अधिकारः अस्ति, किं किम् अनुवर्तते इत्यादिकं सर्वं विचार्य सूत्रार्थः करणीयः भवति। सूत्रार्थः यदा स्पष्टतां याति ततः परं तत्र तस्य अ, उदाहरणे समन्वयनं करणीयं भवति। अस्तु, क्रमशः सूत्रार्थः ज्ञातः। अधुना उदाहरणानि पश्यामः। उदाहरणमस्ति पुरःसरः इति। हम्म, एतदुदाहरणं पुरःसरः। तर्हि पुरः सरति इति विग्रहः भवति, लौकिकः विग्रहः। हम्म, ततः पुरस् इति उपपदे सति सृ धातोः टप् प्रत्ययः। का स्थितिः जायते? पुरस् सृ ट ट एतस्य टकारस्य चुटु इत्यनेन इतसंज्ञा भवति, अकारः अवशिष्यते। पुरस् सृ अ ततः सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण सृ इत्यत्र विद्यमानस्य ऋवर्णस्य गुणः भवति अर् इति। पुरस् स अर् आ पुरस् सरा मेलनेन एषा स्थितिः जायते। पुरस् इत्यस्य यः सकारः तस्य ससजुषोरुः इत्यनेन सूत्रेण ऋत्वं भवति, अपि च तस्य रेफः अवशिष्टः भवति। पुरर् सर पुनः खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य विसर्गः भवति। पुरः सर ततः सुप्रत्ययस्य ऋत्वं, यः सुप्रत्ययः कृतः तस्य ऋत्वं विसर्गः इत्यादिकं कृत्वा पुरःसरः इति रूपं सिद्धं भवति। अत्र विसर्गः अपि भवितुम् अर्हति, मध्ये सकारः अपि भवितुम् अर्हति। वाशरि इत्यनेन विकल्पेन अत्र उभयोः स्थितिः भवितुम् अर्हति। अतः विसर्गः अपि शुद्धः अस्ति, विसर्गाभावोऽपि शुद्धः अस्ति। तर्हि पुरःसरः, तर्हि कोऽर्थः? नाम यः कोऽपि पुरतः सरति, नाम पुरः सरति नाम अग्रे गच्छति। नाम यत्र चिन्तयन्तु किमपि 10 अथवा 10तः अधिकाः जनाः चलन्तः सन्ति, तत्र सर्वेषाम् अपेक्षया अग्रे यः गतिं कुर्वन् अस्ति, अग्रे गच्छन् यः अस्ति, सः पुरःसरः भवति इति अस्य उदाहरणस्य अर्थः। यथा वानरसेनायां श्रीहनुमान् पुरःसरः अस्ति। अथवा अस्माकं राष्ट्रस्य प्रधानमन्त्री भारते पुरःसरः अस्ति। अथवा देवदत्तः कक्षायां पुरःसरः अस्ति। एवं वाक्यप्रयोगाः भवितुम् अर्हन्ति। द्वितीयम् उपपदभूतं सूत्रे पठितम् अस्ति अग्रतः। अत्र मूलतः शब्दः भवति अग्रतस्। इदमपि अग्रशब्दात् तस् प्रत्ययं यदि कुर्मः तर्हि अव्ययं भवति। यथा ग्रामतः, नगरतः, पाठशालातः, तद्वत् अग्रतः इति। अत्र मूलतः मूलशब्दः अग्रतस् इति भवति। तर्हि अग्रे पश्यन्तु, रूपं दत्तमेव अस्ति अग्रतः सरः। अत्र
एतत् डैश् नाम पङ्क्तिः समाप्ता, अतः एकमेव पदम् अस्ति एतत्, नाम अग्रतः सरः, एतत् पृथक् रीत्या पदद्वयं नास्ति, एकमेव पदम् अस्ति इति ज्ञापनाय अत्र एतत् डैश् स्थापितम् अस्ति। हा। तर्हि यथा पुरःसरः साधितः तद्वत् अग्रतः सरः इति साधनीयं। विग्रहः भवति अग्रतः सरति, तावदेव। अन्यानि सर्वाणि कार्याणि पुरःसरः इति वत् भवति। तप्रत्ययः धातोः गुणः अग्रतस् इति शब्दस्य ऋत्वविसर्गं कृत्वा पुनः समस्तपदात् तत्र एतद् सुप्रत्ययः सुप्रत्ययस्य च ऋत्वविसर्गादिकं कृत्वा, अपि च उपपदसमासः अत्र भवति। यत्र कुत्रापि उपपदस्य उपस्थितिः भवति, उपपदम् आदाय अर्थात् उपपदं स्वीकृत्य धातोः कश्चन कृतप्रत्ययः विहितः भवति, तत्र सर्वत्रापि उपपदमतिङ् इति सूत्रेण उपपदसमासः भवति। यश्च समासः तत्र तत्पुरुषसमासस्य एकः भेदः भवति। अस्तु। अ, तर्हि अग्रतः सरः इति रूपमपि साधितम्। इदानीम् अग्रे पश्यन्तु। अग्रेषु इति अस्ति। नाम अग्रे इति एकारान्तः शब्दः इत्युक्तं खलु। यद्यपि एकारान्तः एषः शब्दः न स्वीकृतः यदि, समीचीनम्, अकारान्तः एव यदि स्वीकृतः, तदापि सूत्रे पदं तु पुरोग्रतोऽग्रेषु इत्येव भविष्यति। यथा राम इति अकारान्तस्य किं रूपं भवति? रामेषु। तद्वत् पुरोग्रतोऽग्र इति अकारान्तता यदि स्वीक्रियेत, तदा अपि पुरोग्रतोऽग्रेषु इत्येव रूपमायास्यति। तथापि अत्र अन्तिमशब्दः, नाम अस्मिन् समस्तपदे, प्रथमे समस्तपदे अन्तिमशब्दः एकारान्ततयैव कुतः स्वीक्रियते? तत्र कश्चन विचारः अस्ति, सिद्धान्तपक्षः अस्ति। स च पक्षः सैद्धान्तिकः यदा अस्माभिः अवधानेन श्रोष्यते, तदा एषा स्पष्टता भविष्यति यत् प्रकृते अग्रे इति एकारान्तशब्दः कुतः गृहीतः इति, अथवा कुतः गृह्यते। अस्तु। ततः पूर्वं तृतीयं यद् उपपदम् एकारान्तम् अस्ति इति उक्तम् अग्रे इति, तत्सम्बद्धम् उदाहरणं किम्? तत् उदाहरणं पश्यामः। उदाहरणमस्ति अग्रे सरः इति। अस्य विग्रहः त्रेधा भवितुमर्हति, नाम प्रकारत्रयेण भवितुमर्हति। विग्रहस्य ते त्रयः प्रकाराः मूले एव उक्ताः वर्तन्ते। पश्यन्तु। अग्रं सरति इति अग्रे सरः भवति। अग्रे पश्यन्तु पुनः। अग्रेण सरति इति अग्रे सरः भवति। अग्रे सरति इत्यपि अग्रे सरः भवितुम् अर्हति। समीचीनम्। मया विभज्य उक्तं भवतां सारल्याय, परन्तु अत्र यदि समग्रां पङ्क्तिमेवं पठामि तर्हि पश्यन्तु। अग्रमग्रे, अग्रमग्रेणाग्रे वा सरतीत्यग्रे सरः इति विभज्य यदा कथयामः, तदा अग्रम् अथवा अग्रेण अथवा अग्रे सरति सः अग्रे सरः भवति। तर्हि अग्रं सरति इति यदि वदामः तर्हि अग्रमिति कर्मपदं भवति। समीचीनम्। अग्रेण इति वदामः, नाम द्वितीया विभक्ति अस्ति खलु, अग्रं सरति, तर्हि तत् अग्रम् अग्र अग्रे इति शब्दः कर्मकोटौ प्रविशति, यतः कर्मणि द्वितीया भवति। एवं खलु कर्तरिप्रयोगे। अग्रेण सरति तर्हि तत्र तृतीया विभक्तिः भवति। तर्हि तत्र अग्रेण इति कर्णकोटौ प्रविशति, नाम अग्रेण तृतीया श्रवणेन ज्ञायते, तत्र तृतीया कर्णकारक
कारकं स्यात्। अग्रे सरति, अग्रे सरति इत्यत्र सप्तमी विभक्तिः श्रूयते, अतः सामान्यतया अस्माकं बुद्धिः भवति अत्र अधिकरणकारकम् अस्ति इति। सम्यक्, तर्हि पश्यन्तु, अग्र नाम उपपदरूपेण अग्रम् इति द्वितीयान्तं वा भवतु, अग्रेण इति तृतीयान्तं वा भवतु, अग्रे इति सप्तम्यन्तं वा भवतु, तदा नाम प्रकारत्रयेण अपि अत्र विग्रहः कृतः यदि अस्ति, तर्हि प्रकृते अग्रेसरः इति रूपं सिद्धं भवति। तर्हि त्रिधः इमानि एतान् विग्रहान् वयं दृष्टवन्तः खलु। तर्हि युगपत् पश्यन्तु, त्रीणि अपि रूपाणि निर्मामः। अग्रं सरति इति यदि कथयामः तर्हि लौकिकविग्रहः कथं भविष्यति? अग्र अं सृ। अग्रेण सरति इति वदामः यदि, तर्हि अलौकिकः विग्रहः कथं भविष्यति? अग्र टा सु। अग्रे सरति इति यदि विग्रहं कथयामः तर्हि अलौकिकः विग्रहः कथं भविष्यति? अग्र ङि सृ। एवं खलु। अतः त्रिविधान्यपि इमानि त्रिविधान् अपि इमान् विग्रहान् यदि स्वीकुर्मः, तर्हि तिसृषु अपि आसु अवस्थासु सुपोधातुप्रातिपदिकयोः इत्यनेन सूत्रेण अं टा ङि एतेषां त्रयाणाम् अपि लोपः भवति। समीचीनम्। लोपानन्तरमपि तत्र अग्रे इति शब्दः एकारान्तः एव तिष्ठति। यथा पश्यन्तु, अग्र अं सृ, अम् एतस्य लोपः कृतः। तथापि यदा वयं समासं करिष्यामः तदा एषः अग्रशब्दः एकारान्ततया एव स्वीकरिष्यते। किमर्थम्? यतः सूत्रे एकारान्ततया अस्य निपातनं कृतम् अस्ति। अत्र पश्यतु, अग्रे। एवमेव यदा वयं तृतीयान्तपरतया विग्रहं स्वीकरिष्यामः, अग्रटा इति वदिष्यामः, टा एतस्य लोपानन्तरं यदा समासं करिष्यामः तदा ऑटोमेटिकली एव स्वाभाविकरीत्यैव अत्र अग्रेति एकारान्तः शब्दः समासे प्रवेक्ष्यति। अग्रेसरः, तत् कथं? निपातनवशात्। निपातनं नाम एकारान्ततया एषः एकारः सूत्रे पठितः अस्ति, अतः अग्रे सरति इति यदि कथयामः तदा वयं तदापि तत्र एकारान्तस्य एव अस्य शब्दस्य ग्रहणं कुर्मः। ङि इति प्रत्ययस्य लोपः जातः अस्ति तर्हि अपि सर्वत्र विभक्तीनां लुकुकेन सुपो धातु प्रातिपदिकयोः इत्यनेन। अतः सूत्रे एकारान्ततया अस्य शब्दस्य निपातनं कृतमस्ति इति कारणतः रूपे नाम सिद्धे समस्तपदे तत्र अग्रेसरः इति एकारान्तता एव श्रूयते इति तत्र नाम एकारान्तत्वस्य अत्र प्रयोजनम् अस्ति। तदेव अग्रे उक्तमस्ति। पश्यन्तु किम्? सूत्रे अग्रे इति एदन्तत्वमपि निपात्यते। सूत्रे एकारः इति कदाचित् भवन्तः पुरोकृतोऽग्रेषु इत्यत्र अग्र इति शब्दः अकारान्तः तस्य सप्तमी एषा इति न, एकारान्त एदन्तत्वम् अस्ति अस्य, नाम एकारान्तः एषः शब्दः अस्ति, तद् एकारान्तत्वम् अत्र निपात्यते, निपातनं क्रियते। तर्हि अत्र इदानीं काचित् सूक्ष्मा दृष्टिः करणीया भवति। कश्चन वदेत्, पूर्वपक्षः उपस्थाप्येत केनचन, भोः एकारान्तत्वस्य निपातनस्य अपेक्षा का अस्ति? हम्म। तत्र अग्रे सरति
इति सप्तम्यन्तपरतया विग्रहः स्वीकृतः खलु। इदानीम् एषः पूर्वपक्षः अवधानेन श्रोतव्यः। यदि अत्र एकारान्तत्वनिपातनस्य इतोपि रहस्यं ज्ञातव्यं तर्हि हा पुनः वदामि। पूर्वपक्षी कथयति तत्र सप्तम्यन्तपरतया अग्रे सरति इति विग्रहं यदा कुर्मः, अलौकिकं च विग्रहं यदा कुर्मः, अग्र ङि सृ ङि प्रत्ययस्य कः विशिष्टः भवति इ। अग्र इ सृ पुनः प्रत्ययं कुर्मः, टप् प्रत्ययं कुर्मः, गुणादिकं कृत्वा सर इति पूर्ववत् साधयामः। तर्हि अत्र सप्तम्याः अलुक् भवति खलु। सुपोधातु प्रातिपदिकयोः इत्यनेन ङि प्रत्ययस्य यः लुक् प्राप्तः तस्य लुक् न भवतु, तदर्थं सूत्रद्वयमस्ति खलु। किम्? हरदन्तात् सप्तम्या संज्ञायाम् इति, अथवा तत्पुरुषे कृतिबहुलं, गते वा विगतपाठे वा एतत् सूत्रद्वयस्य स्मरणं कृतमासीत्। यैः क्रमशः पाठः श्रुतः तेषां कृते एषः विचारः नूतनः नास्ति। कः विचारः? अलुक् विचारः। अतः सप्तम्याः लुक् न भविष्यति। सप्तमी ङि इति प्रत्ययः यः अस्ति सप्तम्याः सः तथैव स्थास्यति, तस्य इकारः तत्र तथैव स्थास्यति। अतः तत्र अग्र इ सर आदुगुणः इत्यनेन गुणं करिष्यामः, अग्रे सरः इति रूपं सिद्धं भविष्यति। का वा अपेक्षा अस्ति एकारान्ततया अग्रे इति शब्दस्य निपातनं कृत्वा एतादृशं गुरुभूतं दीर्घस्य व्याख्यानस्य गुरुभूतस्य दीर्घस्य व्याख्यानस्य का अपेक्षा अस्ति इति अत्र पूर्वपक्षः। अस्य पूर्वपक्षस्य समाधानं वस्तुतः अत्र एव अस्ति। यदि वयं सूक्ष्मेक्षिकया साधितानि उदाहरणानि चिन्तयामः, पश्यामः, तर्हि समाधानम् अत्रैव अस्ति। पश्यन्तु, सत्यम् अग्रे सरति इति सप्तम्यन्ततया यत्र विग्रहः स्वीकृतः तत्र तु अस्तु सप्तम्याः अलुकं कृत्वा हरदन्ता हरदन्ता सप्तम्याः संज्ञायाम् अथवा तत्पुरुषे कृतिबहुलम् इत्यनेन सप्तम्याः अलुकं कृत्वा गुणं च कृत्वा अग्रे सर इति रूपं साधयामः। परन्तु यत्र उपपदं सप्तम्यन्ततया न विवक्षितम्, परन्तु द्वितीयान्ततया विवक्षितम् अथवा तृतीयान्ततया विवक्षितम्, तत्र कथम् एकारम् आनेष्यति भवान्? उदाहरणाय अग्रं सरति इति अग्रे सर इति साधितं खलु। का अलौकिक स्थितिः? अग्र अम् सृ ट। तर्हि अम् एतस्य सुबधातु प्रातिपदिकयोः इत्यनेन लुकं कुर्मः। कदाचित् अस्तु तत्पुरुषे कृति बहुलम् इत्यादिकं कृत्वा कदाचित् अमः अलुक् कृतश्चेदपि चिन्तयन्तु, अमः अलुक् कृतः यथा ङि एतस्य अलुक् कृतः तद्वत् अमः अपि अलुक् कृतः यदि, तर्हि अपि किम् अवशिष्यते? अग्र अम् सर। अमि पूर्व इत्यनेन पूर्वरूपं भविष्यति अग्रं सरः, मकारस्य अनुस्वारः भविष्यति अग्रं सरः इति अनिष्टं रूपं भविष्यति। एकारं कथम् आनेष्यति भवान्? न शक्यते खलु। अतः किं करणीयम्? एषः अग्रशब्दः अत्र एकारान्ततयैव स्वीकरणीयः। सूत्रे एकारान्ततया अस्य निपातनं कृतम् अस्ति। निपातनं नाम पाठः कृतः अस्ति। एकारान्ते एकारान्तत्वेन अस्य
पाठे स्वीकृते तु कोऽपि क्लेशः एव नास्ति। अम् एतस्य लुकं करोतु, तदनन्तरं समासावस्थायां निपातनबलात् एषः शब्दः एकारान्तः भविष्यति। अतः अग्रं सरति इति वा विग्रहः भवतु, तदापि अग्रे सरः इति रूपं लप्स्यते। अग्रेण सरति इति वा विग्रहः भवतु, तदापि अग्रे सरः इत्येव रूपं लप्स्यते। अग्रे सरति इति सप्तम्यन्ततया यदस्ति तत्रापि अग्रे सरः इत्येव प्रयोगः लप्स्यते। अतः सप्तम्यन्तपरतया यदा विग्रहः क्रियमाणः अस्ति तदा अग्रे इति एकारान्तत्वेन निपातनस्य प्रयोजनं यद्यपि न स्यात्, तत्र एकारान्तता कदाचित् अलुकः कारणात् सिद्ध्येत्, परन्तु सा एकारान्तता अग्रे शब्दस्य द्वितीयान्ततया यदा विग्रहः क्रियमाणः अस्ति, तृतीयान्ततया वा यदा विग्रहः क्रियमाणः अस्ति, तदा अपि अपेक्षिता। का एकारान्तता? कस्य? अग्रे शब्दस्य। यतः वाङ्मये तथा प्रयोगः दृश्यन्ते। वाङ्मये अग्रेसरः इति प्रयोगः कृतः अस्ति, परन्तु तस्य अर्थः सप्तम्यन्तपरतया न दृश्यते। तत्र सप्तम्यन्त उपपदस्य सप्तम्यन्तपरतया अर्थः अर्थः नास्ति। क्वचित् प्रसङ्गे क्वचित् अस्ति अपि, क्वचित् नास्ति। क्वचित् द्वितीयान्त परतया विग्रहः अस्ति, क्वचित् द्वितीयान्तपरतया तत्र अर्थः अस्ति। यथा अग्रं सरति इति अग्रे सरः। महोदय एकः प्रश्नः पृच्छामि वा? एकक्षणं नमस्कारः। एकक्षणं समापयामि विचारम्। एकक्षणम् आगच्छामि। एवमेव अग्रेण सरति इति क्वचित् तृतीयान्तपरतया विग्रहः श्रूयते। क्षन्तव्य, अग्रे सरः इत्यस्य तृतीयान्तपरतया अर्थः क्वचित् अस्ति वाङ्मये। तर्हि तस्य अर्थस्य सिद्धिः अपि करणीया, अन्वाख्यानमपि करणीयम्। प्रयोग प्रयोग अग्रे सरः इत्यस्मात् प्रयोगात् त्रिविधः अर्थः यः वाङ्मये दृश्यते। प्रथमः अग्रं सरति, द्वितीयः अग्रेण सरति, तृतीयः अग्रे सरति। एतादृशस्य सर्वस्यापि अर्थस्य तत्र अपेक्षा अस्ति। अतः तत्र अतीव विचिन्त्य वाङ्मयस्य सम्यक्तया अध्ययनं कृत्वा अस्माकं कृते भाष्यादिषु ग्रन्थेषु उत्तरवर्तिनः ऋषयः एतं सिद्धान्तं ज्ञापयन्ति यत् पुरोगृतोऽग्रेषु सर्ते इत्यत्र अग्रे इति एकारान्ततया निपातितम् अस्ति भोः। अस्य तत्र नाम सप्तम्यन्ततैव निर्वाहः भवति इति न शङ्कनीयम्। समीचीनं। हा, एषः विचारः अधुना सम्पन्नतां गतः। इदानीं पृच्छतु महोदय, काचित् प्रश्नं करोति स्म, पृच्छतु कृपया। पूर्णतया न समाप्तः अस्ति एषः विचारः, अग्रे इतोपि विचारः अस्ति, परन्तु एतावति भागे तत्र या जिज्ञासाः सन्ति पृच्छन्तु। यतः सैद्धान्तिकविचारे प्रश्नाः भवन्ति, निश्चयेन तत्र नि स्पष्टता इति कर्तव्या। प्रत्ययम् उक्तवान् खलु महोदय? नि इति प्रत्ययम् अत्र इ एव तिष्ठति इति। नि प्रत्ययं केन सूत्रेण भवति अत्र? तत्र विग्रहे अग्र ङि इति भवति खलु, सः तु अस्ति खलु। किं पश्यतु, अग्रिति प्रातिपदिकम् अस्ति, ज्ञाप्रातिपदिकात् इति अधिकारे स्वौजसमौढ षष्ठाभ्यां भिसङेभ्यां व्यसङसि भ्यां व्यस ङि ओ सुप् ङि ओ सुप् ङि इति प्रत्ययः अत्र तेन सूत्रेण भवति। तत्रापि काचित् प्रक्रिया आमामां भवति। समीचीनं महोदय। न तत्रापि काचित् प्रक्रिया भवति। नाम ङि प्रत्ययस्य आनयने केवलं स्वौजस्मौट् इत्येव सूत्रं कारणं न भवति। ङि प्रत्ययः कस्याः विभक्तेः अङ्गभूतः? सप्तम्याः। ङि ओस् सुप् इति सप्तमी अस्ति। आमाम् सप्तमी कस्मिन् अर्थे भवति? अधिकरणार्थे भवति। यद्यपि अन्येपि बहवः अर्थाः सन्ति, यदि वयं कारकं पठामः तर्हि अस्य अधिकरणत्वम् अग्रे एतस्य अधिकरणत्वसम्पादनाय किं शास्त्रम् अपेक्षितं भवति? आधारोऽधिकरणम् इति। तत्रापि आधार त्रिविधे आधारे अपि
कः एषः आधारः इति सर्वं सूत्रजालं परस्परं सम्बद्धं भवति। तत् सूत्रजालं पुरस्कृत्य एव सर्वत्र विचारः क्रियते। उत्तमम्, अस्तु, चिन्ता नास्ति। वंशी महोदये, भवत्याः कः प्रश्नः? नमस्कारः महोदय। प्रश्नः नमो। नास्ति। आम् तत्र लीप्रत्ययस्य लुक् विषये तत्र स्तम्भकर्णयोरविजपोः जमिजपोः इति आम् सूत्रे तत्र पठितम् आम् आम् तत्पुरुषे कृते इति आम् आम् तत्र अस्ति। तत्र तत् एतत् प्रकारद्वयं तत्रैव उक्तमासीत्। हलदन्ताः सप्तम्य हलदन्तात् सप्तम्या तत् संज्ञायाम् इति, अथवा तत्पुरुषे कृति तत्पुरुषे कृते इति। भवति। तद्वद् अत्रापि भवितुमर्हति खलु इति पूर्वपक्षः। तदनन्तरम् अन्ततः समाधानं क्रियते। नैव एकारान्तता स्वीकरणीया, येन यत्र द्वितीयान्ततया तृतीयान्ततया विग्रहः अस्ति तत्रापि एकारः यथा श्रूयेत, तदर्थम्। समीचीनम्। अधुना तर्हि वयम् अग्रे गच्छामः, अग्रे पश्यामः। इदानीम् अग्रे इति एकारान्ततया निपातितः शब्दः तत्र सूत्रे। तर्हि क्वचित् वाङ्मये तत्र अग्रे इति शब्दः एकारान्ततया नापि श्रूयमाणः वर्तते प्रयोगे। अतः तत्र कथं प्रयोगसिद्धिः तत् पृच्छति अग्रे। पश्यन्तु, कथं तर्हि यूथं तदग्रसरगर्वितकृष्णसारम् इति। हा? यूथः नाम समूहः भवति। क्वचित् काव्यस्य पङ्क्तिः वर्तते एषा। यूथं तदग्रसरगर्वितकृष्णसारम्। अस्यां पङ्क्तौ अग्रसर इति प्रयोगः कृतः अस्ति। तद् प्लस् अग्रसर इति अस्ति। पश्यन्तु, अत्र पश्यन्तु, अत्र समस्तपदम् अस्ति। तद् एकः शब्दः भवति, अग्रसर द्वितीयः, गर्वित तृतीयः, कृष्ण चतुर्थः, सार पञ्चमः। समासविचारं कुर्मः यदि, तर्हि इतोपि अस्य बहुधा विग्रहाः भवन्ति। तावत् सर्वम् अधुना न गच्छामः। मुख्या धारा यस्य विचारस्य अधुना प्रचलन्ती वर्तते तमेव विचारं स्वीकृत्य अधुना अत्र वयं प्रवर्तेमहि। आम्, तर्हि अग्रसर इति अस्ति। अत्र कथं न अग्रेसर इति श्रूयते? अस्तु, श्रूयते चेत् तर्हि अस्य अन्वाख्यानं किमर्थं न कृतं, किमर्थं न क्रियते? अन्वाख्यानं नाम व्याकरणमाध्यमेन व्युत्पत्तेः कथनम्। अग्रं सरति अग्रे सर साधितम्, अग्रेण सरति अग्रे सर साधितम्, अग्रे सरति अग्रे सर इति साधितं। तर्हि एतत् कथम् अग्रसर इत्यपि श्रूयते खलु? अत्र कथं समन्वयनं स्यात् इति चेत् अत्र समाधानम् उच्यते। किं समाधानम् उच्यते? बाहुलकात् हरदत्त, बाहुलकात् इति हरदत्तः। सम्यक्। हरदत्त महोदयः प्राचीनव्याकरणे कश्चन प्रसिद्धः आचार्यः। यथा नव्यव्याकरणे सन्देहे जाते अन्तिम प्रामाण्यं यस्य स्वीक्रियते सः भवति नागेशभट्टः, भट्टोजी नागेशः, क्षन्तव्यं, नागोजी भट्टः। भट्टोजी दीक्षितात् अपि अग्रे। भट्टोजी दीक्षितस्य समर्थकः एव। यत्र भट्टोजी दीक्षितमहोदयः भाष्यविरुद्धं कथयति तत्र खण्डनमपि करोति। कः? नागेशः।
एवमेव प्राचीनव्याकरणे प्रसिद्धः ग्रन्थः भवति काशिका। तस्य काशिकाग्रन्थस्य प्रसिद्धः काचित् व्याख्या अस्ति पदमञ्जरी। तस्याः व्याख्यायाः एषः आचार्यः रचयिता भवति। प्राचीनव्याकरणे जाते कस्मिंश्चित् सन्देहे काशिकापङ्क्तौ पङ्क्तेः अवगमने अन्ततः हरदत्तः तत्र प्रमाणतया स्वीक्रियते। न यद्यपि मुनित्रयमेव प्रमाणं भवति, पाणिनिः, कात्यायनः, पतञ्जलिः, परन्तु त्रयाणां मुनीनां वचनम् अवगन्तुम् अस्मदादीनां सामान्यानां कदाचित् सामर्थ्यं न भवति। अतः अस्माकं कृते सरलतया बोधयन्ति उत्तरवर्तिनः केचन आचार्याः, यैः इतोपि स्वकीयं जीवनमेव दत्त्वा शास्त्रे श्रमः कृतः भवति। तादृशः प्राचीनेषु एषः हरदत्तः अभूत्। सः समाधानं करोति, नाम अस्मिन् प्रयोगे तदग्रसरगर्वितकृष्णसारम् इत्यत्र अस्मिन् प्रयोगे तत्र अग्रसर इति शब्दः कथं सिद्धः भवति। हरदत्तस्य च सा युक्तिः भट्टोजिदीक्षितमहोदयेन अपि सादरं स्वीकृता वर्तते, खण्डनं न कृतम् अस्ति। यतः यत्र तत्र प्राचीनैः किञ्चित् भाष्यविरुद्धम् अथवा असङ्गतम् उक्तं भवति, तत्र निश्चयेन नव्याः तत्र परिष्कारं कुर्वन्ति। यद्यपि खण्डनस्य अर्थः एषः न भवति यत् खण्डनम् ईर्ष्यावशात्, द्वेषवशात्, कस्मिंश्चित् कोपभावः अस्ति तद्वशात् खण्डनं क्रियते इति न। खण्डनमण्डनप्रणाली किमर्थः वर्तते? तत्त्वबोधाय एव अस्ति। तत्त्वस्य बोधः भवतु तदर्थमेव अस्ति। खण्डनमण्डनं पूर्वपक्षोपस्थापनं, तस्य उत्तरपक्षिणा समाधानकथनं, तत्र युक्तिः अस्ति चेत् तस्याः युक्तेः ग्रहणं, तस्याः एव च स्वीकारः। तर्हि अत्र पश्यन्तु, अग्रे अग्रसर इति। तर्हि अत्र अग्रसर इति यः प्रयोगः कृतः वर्तते, तत्रापि अग्रे नाम इदानीम् अग्रे इति एकारान्तता अस्ति खलु। अत्रापि अग्रे अग्रे इति उपपदे सति कथञ्चिदपि अत्रापि यदि विग्रहः कृतः, अग्रं सरः, अग्रसरः, अग्रेण सरः, अग्रसरः, अग्रे सरः, अग्रसरः, एवं रीत्या त्रिधापि अत्र विग्रहः यदि कृतः, तदा अत्र सूत्रे तु एकारान्तः शब्दः साधितः खलु। अग्रेसरः इति किमर्थं न भवति? नाम अत्रापि एकारान्तता अग्रे इति शब्दस्य कुतः न आयाति? तस्य उत्तरमिदमेव, बाहुलकात् इति। समीचीनं। नाम अत्र बहुलशब्दः अस्माकं कृते नूतनः नास्ति। ये अत्र आरम्भात् पठन्तः सन्ति अथवा भवतां पूर्वज्ञानम् अस्ति तत्र बहुलपदार्थस्य, बहुलशब्दः इतः पूर्वं कौमुद्यां वा अष्टाध्याय्यां वा बहुत्र चर्च्यते। तस्य लक्षणं, तस्य प्रसिद्धाः चत्वारः अर्थाः भवन्ति। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा, क्वचिदन्यदेव, विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति। एवं चत्वारः यः अर्थाः वर्तन्ते, तर्हि तेषु अर्थेषु वयं अपेक्षितम् अर्थं पुरस्कृत्य अत्र रूपसिद्धिं कर्तुं शक्नुमः। यथा एकम् एकारान्तेषु एकारान्ते अग्रे इति उपपदे सति सृधातोः टप् प्रत्ययः भवति, अथवा अग्रे इति उपपदे सति सृधातोः टप् प्रत्ययः यदा भवति तदा अग्रे इति शब्दः एकारान्तः एव भवति इति खलु कथयति सूत्रं। किं पुरोग्रतोग्रेषु सर्ते? परन्तु बहुलग्रहणसामर्थ्यात् क्वचिदन्यदेव इत्यपि अर्थः यदि स्वीक्रियते,
अन्यदेव नाम यत्र अग्रे इति एकारान्तता नास्ति अकारान्तता एव अस्ति तादृश अग्र इति उपपदे सत्यपि सृधातोः टप् प्रत्ययः भवितुमर्हति अग्रसर इति शब्दः साधयितुं शक्यते समीचीनम् अतः बहुलग्रहणम् एकं शस्त्रं भवति वैयाकरणानां परन्तु तदेव यथा पूर्वम् उक्तः एव एषः विचारः अधुना पुनरपि वदामि बहुलग्रहणस्य आलम्बनम् अथवा पृषोदरादिगणः अपि एकः तादृशः भवति यानि उदाहरणानि सूत्रैः न सिद्ध्यन्ति आचार्यः पाणिनिः उक्तवान् तानि उदाहरणानि भवन्तः मम पृषोदरादिगणे स्थापयन्तु अपि च ते शब्दाः ऑटोमेटिकली एव सिद्धाः सन्ति सूत्रैः तान् शब्दान् साधयितुं यत्नं मा कुर्वन्तु सूत्रों के द्वारा उसकी सिद्धि करने के लिए शीर्षासन मत करो अगर वो सूत्रों से सिद्ध नहीं हो रहे हैं उन सूत्रों को लाइए और प्रशोदरादि गण में रख दीजिए ऐसे ही कुछ शब्द ऐसे हैं जो साक्षात सूत्र से सिद्ध नहीं होते उन्हें उन्हें लाइए पकड़िए और बहुल ग्रहण मैंने कहा है उससे उनकी सिद्धि कर दीजिए परंतु क्राइटेरिया देयर इज वन क्राइटेरिया यस्य कस्यापि उक्तम शब्दम आनीय वयम अत्र वदामः बहुलग्रहणेन सिद्ध्यति भोः अथवा प्रशोदरादिगणे स्थापनेन सिद्ध्यति भोः तथा न भवति क्राइटेरिया महाभाष्यकारेण पतञ्जलिना स्वयम् उक्तः वर्तते किं कः क्राइटेरिया शिष्टप्रयोगः स्यात् सः शिष्टाः च के इत्यपि अस्माभिः बहुवारं विचारः कृतः अस्ति एतस्मिन् आर्यावर्ते आर्यनिवासे अलोलुपाः कुम्भिधान्याः अगृह्यमाणकारणाः कस्याश्चित् विद्यायाः किञ्चिदन्तरेण पारङ्गताः तत्र भवन्तः शिष्टाः इति कथयति भगवान् भाष्यकारः पतञ्जलिः भाष्ये एतस्य सामान्येन अर्थं कथयामि चेत् ऋषयः मुनयः योगिनः अतः तादृशेन एव शिष्टेन केनचन यूथं तदग्रसरगर्वितकृष्णसारम् इति प्रयोगः कृतः अतः तस्य प्रयोग तस्य तेन कृते अग्रसर इति प्रयोगे नाम पाणिनीया व्यवस्था साक्षात् न दृश्यते चेत् वयं तत्र बहुलग्रहणस्य आश्रयणं स्वीकर्तुं शक्नुमः अतः एकारान्तता यदा नास्ति अग्रशब्दस्य तदापि सृप्रत्यय सृधातोः नाम तादृश अग्र इति उपपदे सति सृधातोः टप्रत्ययं कृत्वा अग्रसर इति रूपं वयं साधयितुं शक्नुमः समीचीनम् इति एषा युक्तिः हरदत्ताचार्येण अस्माकं कृते प्रदर्शिता वर्तते आगच्छन्तु एकवारं हरदत्तं पश्यामः किं कुत्र सः उक्तवान् अस्ति पुरोग्रतोग्रेषु सर्तेः इति वयम् एतत् एकवारं पश्यामः एकवारं तस्य व्याख्यानं पश्यामः पुरोग्रतोग्रेषु सर्ते अत्र पश्यन्तु एषा अस्ति पदमञ्जरी सः किमपि उक्तवान् वा हा पश्यन्तु पुरोग्रतो यग्रे इत्यादि इत्यादि सर्वं विवरणम् उक्तवान् अन्ते पश्यन्तु कथं यूथं तदग्रसरगर्वितकृष्णसारम् इति कृत्यल्युटो बहुलम् इति समर्थनीयम् इति अस्ति अपि च हरिः ओम् कृत्यलुटो बहुलम् आरम्भात् ये पाठं शृण्वन्तः सन्ति तान् वदन्नस्मि अन्येषां पूर्वज्ञानम् अस्ति चेत् चिन्ता नास्ति वदन्तु सर्वान् अस्मि परन्तु पूर्वम् एषः विचारः कृतः अतः विशेषेण तान् वदन् अस्मि अन्यैः यदि पाठः आरम्भात् श्रुताः तर्हि तेषामपि अत्र अवगमनं भविष्यति कृत्यल्युटो बहुलमिति अस्ति खलु प्रकृते तु कृत्यप्रत्ययस्य प्रसङ्गः नास्ति न च ल्युटः प्रसङ्गः अस्ति एवं खलु अतः कथं कृत्य नाम कृत्यप्रत्ययः यदि स्यात् तत्र बहुलग्रहणं
युज्यते। ल्युट् प्रत्यय प्रसंगः स्यात् तत्र बहुलग्रहणं युज्यते। अत्र तु टप् प्रत्यय प्रसंगः अस्ति। टप् प्रत्ययश्च न तु कृत्यः न च ल्युट् इति चेत् पूर्वम् अस्माभिः सिद्धान्तः प्रतिपादितः अस्ति यत् किमस्ति निपातनबाहुल्ययोः कः भेदः एकक्षणं वदिष्यामि। हा, पूर्वम् अस्माभिः सिद्धान्तः प्रतिपादितः अस्ति चेत् अस्ति किं कः सिद्धान्तः भाष्यसिद्धान्तः कः कृत्यलुटो बहुलम् इत्यपेक्षया कृतो बहुलम् इति वक्तव्यम्। कृतो बहुलम् यदि उच्येत तर्हि तु तत्र कृत्याः अपि गृहीताः भविष्यन्ति, ल्युडादयः कृतः अपि गृहीताः भविष्यन्ति, येषु च एषः टप् प्रत्ययः अपि अन्तर्भवति। अतः तादृश पदमञ्जरीकारस्य हरदत्तस्य सः विचारः अत्र यथावत् भट्टोजिदीक्षितमहोदयेन गृहीतः वर्तते। एतेन किं ज्ञायते? एतेन ज्ञायते यत् पश्यन्तु, अस्माकं भट्टोजिदीक्षितमहोदयः सर्वात्मना प्राचीनं खण्डयति इति नास्ति, तथा नास्ति। यद्युक्तियुक्तम् अस्ति, अस्ति खलु एका युक्तिः, युक्तियुक्तं वचोग्राह्यं बालादपि शुकादपि, कि भैया जिस वचन में युक्ति है उस वचन को तो हमने एक छोटे बच्चे से भी ग्रहण करना है। बच्चा तो बच्चा, शुकादपि तोते से भी, पैरट से भी हमने उसका ग्रहण करना है। अतः एषः तु महान् विद्वान् पंडितः आसीत् हरदत्ताचार्यः। अतः तस्य एतं सिद्धान्तं पुरस्कृत्य अत्र एषः प्रयोगः साधितः। अपि च अग्रसर तत्र अस्मदादयः एतं प्रयोगं स्वातन्त्र्येण कर्तुं न शक्नुमः। अस्माभिः तु पाणिनेः परिधौ एव स्थातव्यम्, अग्रेसरः इति वक्तव्यम्। हम्म? ते शिष्टाः एव भवन्ति येषां प्रयोगाणां साधनाय बहुलग्रहणम् आश्रयणीयं भवति। अब जय कृष्ण बोले कि भैया ये प्रयोग जय कृष्ण कर रहा है, बहुल ग्रहण का सहारा लो और जय कृष्ण के प्रयोग की सिद्धि कर दो। नैव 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 नैव, जय कृष्णः शिष्टः न, जय कृष्णः तु लौकिकः जनः, शिष्टः तु कोटिकोटिषु कश्चन एकः भवति। भाष्ये यद् लक्षणम् उक्तं तद् लक्षणं तस्मिन् अप्लै भवेत्, तदा सः शिष्टः भवति। अतः अस्माभिः तु अग्रेसरः इत्येव प्रयोगः करणीयः। आं शिष्टानां शिष्टकवीनां च प्रयोगसाधनाय एतादृश्यः युक्तयः तत्र वैयाकरणानां सविधे भवन्ति, याः अस्माभिः अवगन्तव्याः प्रवर्तनीयाश्च भवन्ति। अस्तु, एतं विषयम् आदाय अपि प्रश्नं स्वीकरिष्यामि। कश्चन प्रश्नः आगतः, ललितावर्या पृच्छन्ती अस्ति, निपातनबाहुल्ययोः कः भेदः? निपातनं नाम सिद्धप्रक्रियस्य निर्देशः निपातनम् इत्युच्यते। जिसकी प्रक्रिया सिद्ध है, अर्थात यस्य सूत्रस्य अथवा यस्य कस्यापि कार्यस्य करणाय किमपि सूत्रं न उक्तं वर्तते, परंतु सूत्रे तत्कार्यं साक्षात् निर्दिष्टं वर्तते। यथा अग्रम, अग्रेण इत्यादि विग्रहे सति अग्रशब्दः तस्य एकारान्तता कथम् आगच्छेत् इति वक्तुं पृथक्तया सूत्रं न उक्तं वर्तते। यथा सप्तम्याम् आगच्छति खलु, अग्र ङि अग्र इ गुणः कृतः अग्रे इति साध्यते। एवं द्वितीयान्ततया अपि कुछ अलग सूत्र बोल देते कि भैया द्वितीयांते विग्रहे सति एकारान्तता एवं न उक्तम्। साक्षात् सः शब्दः साधितः, साक्षात् सः शब्दः सूत्रे पठितः। एतदर्थं भवन्तः एषः विचारः पूर्वं सन्धिप्रकरणादारभ्य प्रवर्तते। तत्र क्रय्यस्तदर्थे इति एकं सूत्रमस्ति। शक्य क्रय्यस्तदर्थे शक्यार्थे कथमस्ति सूत्रं विस्मरन्नस्मि, क्षणमेकं वदामि। अत्र पश्यन्तु, शक्यजय्यो कथमस्ति, तत्र विस्मृतवान्। क्रय्यस्तदर्थे इति एकमस्ति, अत्रैव पश्यन्तु। अत्र क्षय्यजय्यौ शक्यार्थे, अत्र क्षय्यशब्दः जय्यशब्दः क्रय्यशब्दः च, एतेषां साधनाय पृथक्तया सूत्रं न उक्तं, परन्तु साक्षात् पठनं। सरलतया वदामि चेत् सिद्धस्य शब्दस्य सूत्रे पठनं
निपातनमिति उच्यते। बाहुल्यं यदि भवत्या अवगन्तव्यम् इतोपि विस्तरेण, मया सामान्यतया अत्र उक्तं, परन्तु विस्तरेण यदि वक्तव्यं, विस्तरेण यदि अवगन्तव्यं तर्हि भवती तत्र आरम्भात् शृणोतु पाठान्। तत्र क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा, क्वचिदन्यदेव, एते चत्वारः प्रसिद्धार्थाः पूर्वं सुव्याख्याताः वर्तन्ते ललिता महोदय। हाँ जी, कापि अस्तु वदन्ती महोदय, आसीत्? धन्यवादाः। हाँ, अस्तु अस्तु। हाँ, अद्यतनपाठं पुरस्कृत्य भवतां कोऽपि प्रश्नः अस्ति चेत् उपस्थापनीयः। अन्यः यदि स्पष्टं तर्हि वयम् अद्यतनपाठम् अत्रैव उपसंहर्तुकामाः स्मः। पूर्वे कर्तरि इत्यतः वयम् अग्रे पठिष्यामः। अपि च एकक्षणं, मङ्गलानन्तरम् एकां सूचनां दास्यामि। यदि प्रश्नः अस्ति तर्हि पृच्छन्तु, तदनन्तरं मङ्गलाचरणं करिष्यामः। मङ्गलाचरणं यदि सम्पन्न तत अनन्तरम् एकनिमेषं भवतां स्वीकरिष्यामि। अस्तु, मन्ये प्रश्नः नास्ति, तर्हि मङ्गलाचरणं भवतु। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। एवञ्च अस्माकं क्रमे वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणस्यास्य 30 एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।